अधिकारिणीश्वराय नन्दासनाय नमः, पद्मासनाय नमः, योगासनाय नमः, फलासनाय नमः, विमलासनमध्ये महापुस्तकेश्वराम्बिका आवाह्य सर्वोदारणात्मपूजनेश्वराय मङ्गलस्वरूपिणदाम्बिका सुन्दरलक्ष्मी परिपूर्णदाम्बिकाय मङ्गलस्वरूपिणदाम्बिका वाणी अम्बिकाय केश्वराम्बिकाय नमः, वाग्देवी अम्बिकाय केश्वराम्बिकाय नन्दाय नमः, पद्मासनाय नमः, पद्मासनाय नमः, योगासनाय मलासनाय मलासनाय मध्यमूर्तकेश्वराय मङ्गलाम्बिका देवीश्वराय मङ्गलस्वरूपिणे सर्वाभूतकेश्वराय दुर्गाम्बिका देवीये नमो नमः, केश्वरानन्दासनाय नमः, विमासनाय नमः, योगासनाय नमः, मलासनाय नमः, विमलासन मध्यमूर्तकेश्वराम्बिका देवीये नमः, मङ्गलस्वरूपिण्य महालक्ष्मी अम्बिका देवीये नमो नमः, नन्दासनाय नमः, पद्मासनाय नमः, योगासनाय मलासनाय नमः, मलासन मध्यमकामूर्तिस्वरूपिण्य देवताम्बिकाय दासत्यर्थ सर्वाभरणकेश्वराय मङ्गल बाला द्रवர सुन्दरी अम्बिका देवीये नमो नमः, केश्वरा बाळे अम्बिका देवीये नमो नमः, नन्दासनाय नमः, सिंहासनाय नमः, योगासनाय नमो नमः, विमलासनाय नमः, विमलासन मध्यमकामूर्तिस्वरूपिण्य आवाहनादि सर्वोपचारकां समर्पयामि केश्वरा आवाहन सर्वोपचार विशेष आसनादीन् समर्पयामि केश्वरा आसनमूर्तये नमो आवाहनकेश्वराय आसनादि प्रदंसने भाम्बिकाय नमो नमः, सत्याम्बिकाय सप्तमाधाम्बिका देवीश्वराम्बिकाय मङ्गल आसन स्वरूपिणदाम्बिका शुद्धासन शैवासन मङ्गलादिकामूर्तिदेव्ये नमो नमः, केश्वरा आवाहन देवताम्बिकाय नमो नमः, ब्राह्म्यम्बिका देवीश्वराय सर्वप्रियञ्च विजयनन्दकेश्वरा ध्यानार्यन्तकेश्वराय विजयमुद्रान्तकेश्वरावाहनन्तकेश्वराय मङ्गल ध्यानन्तकेश्वरां देवतव्या विद्या देवस्थिता भवोपवाः सर्वाभरणमोहितश्रयतां सर्वस्वरूपिण्य उमादेव्ये नमो नमः। ॐ श्रीं मङ्गलमागेश्वरी नमो नमः। ॐ मागेश्वरि मङ्गलं देवी मगासरूपनारायण पीठकान् सर्वापीठप्रदायिन्यगाय मङ्गलसौभाग्य ॐ सर्वत्रियन्तकेश्वराय मङ्गलमागेश्वरि कौमार्यम्बिका देव्ये नमो नमः। सर्वाभरणकाय सर्वक्षसेवकां विद्या देवा भवति आज्ञानपुरुषो देवो बृहस्पतिः मङ्गलप्रियकाय कौमार्यम्बिकायै नमो नमः। मङ्गलस्वरूपिण्यकेश्वराय सर्वत्रियन्तकेश्वराय ब्राह्मी मागेश्वरि कौमारि वैष्णवी अम्बिका देव्ये नमो नमः। आज्ञा देवो महो देवो वृषकम् सर्वत्रिय महामलको देवकेश्वराय मङ्गल वैष्णवी अम्बिका देव्ये नमो नमः। मङ्गलश्री वारागिम्बिका ध्यानन्द कुम्भकेश्वराम्बिकाय सत्यर्थं वारागि देवलिखितका शरणाभरणपूजितका सकल दुःखनिवारणार्थ्यका मङ्गलवाराग्यम्बिकायै नमो नमः। लक्ष्मीपरिपूर्णदाम्बिकात्यन्तकेश्वराय सर्वत्रयञ्जगेश्वराम्बिकाय वैष्णवी अम्बिका देव्ये नमो नमः। सहस्र देवाम्बिकाय दासत्यर्थकेश्वरा वैष्णवीं भजतां देवी सर्वतो भयपूर्णः सर्वाभरण पूजितन्तकेश्वराय मङ्गलस्वरूपिणीदाम्बिकाय मङ्गलस्वरूपिणी देवी देवी नमो नमः। मङ्गलस्वरूपिणी चामुण्डी अम्बिका देवी नमो नमः। कालीस्वरूपिण्य देवतां मङ्गलप्रियतां स्वरूपिकां सर्वदृष्टज्ञां च वेता मङ्गलचामुण्डी अम्बिका देवी नमो नमः। मङ्गल वाक्वादिनी अम्बिका देवी नमो नमः। विद्यां देवीं सहस्रवाक्परिदेवीं सर्वाभरणभूषितोत्प्रयतां सकललोकक्षितां सर्वाभरण वाणीयम्बिकायै नमः। महालक्ष्मीम्बिका देव्यै नमो नमः। देवसहितां विगाद्यर्थमङ्गलस्वरूप्य दुर्गाम्बिका देवीश्वराय मङ्गलादि वाग्वादिनि अम्बिका देव्यै नमो नमः। केश्वराय सर्वत्रयन्तराम्बिकायत्यर्थमङ्गलं देवाप्रियका सर्वाभरणभूषिता सहस्रवर्णमण्डिताम्यगाय सर्ववेदान्त तात्पर्यगाय मङ्गलभूम्ये नमो नमः। केश्वराय मङ्गलमहालक्ष्मीम्बिका देव्यै नमो नमः। देवाप्यगाय देवसहिताम्बिकाय स्वर्णाभरणभूषिताय कमलधारिण्य मङ्गलमहालक्ष्मीम्बिका देव्यै नमो नमः। केश्वराय बाला त्रिपुरसुन्दर्यम्बिका देव्यै नमो नमः। केश्वराम्बिकाय दास्यर्थम् ॐ देवं सद्वो व्रयं देवो बृहस्पतिः आज्ञं देवो महादेवो बृहस्य मङ्गल महालयम्बिका देव्यै नमो नमः। ध्यानं कुर्यात् आवाहनादि सर्वोपचारस्य सम्भोज्य अत्यन्तविश्वकेश्वराय मङ्गलस्वरूपिण्य सहस्राम्बिकाय मङ्गलस्वरूपिण्य विधानगाय नमो नमः। सहस्रवर्णपण्डिताम्बिकाय इत्यर्थं धान्याम्बिकाय दास्यर्थं मङ्गलस्वरूपिण्य विशेषकलसहिताम्बिकाय दास्यर्थकेश्वरा दुःखाञ्जगत्वकेश्वराय सर्वं विशेषनिधे।